परमामाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् ॐ शान्तिः शान्तिः शान्तिः। ईषत् विषयः अस्माकम् अवशिष्टः, तस्मिन् विषये वयं विचारं कुर्मः। तान्ते दोषः दीर्घत्वं स्यात्। दोदत् भोः इत्यत्र तकारादौ प्रत्यये परे सति डुदाय दाने धातोः स्थाने दत् इति आदेशः कर्तव्यः। दथ इति आदेशः कर्तव्यः। दद इति आदेशः कर्तव्यः। दध इति वा आदेशः कर्तव्यः। इति चत्वारः विकल्पाः आसन्। तत्र प्रथमे विकल्पे दोषः प्रदत्तः यत् तान्ते दोषदीर्घत्वं स्यात्। अत्र दीर्घत्वं कथम्, अस्य दोषस्य विचारः। अत्र किं भवति, यदा नी परि इति इत्यादिः इगन्त उपसर्गपूर्वकः डुदाय दाने धातुर्वर्तते, तदा किं वर्तते, नी उपसर्गः वर्तते। अग्रे अस्ति डुदाय दाने धातुः, तस्मात् निष्ठा प्रत्यये कृते सति नी दा त इति स्थितौ किं भवति, अजन्त उपसर्गात् परस्य भूसंज्ञकस्य डुदाय दाने इत्यस्य धातुः स्थाने तकारादेशः भवति। अच उपसर्गात् तः इति सूत्रेण। एकाग्रीभूय शृण्वन्तु। नी दा त इति स्थितिः। इदानीम् अच उपसर्गात् तः इति सूत्रेण किं भवति, डुदाय दाने धातोः यः आकारः तस्य स्थाने तकारादेशः भवति। तस्य स्थाने तकारादेशः। तस्य स्थाने किमर्थं भवति, अलुन्त्यस्य इति परिभाषया। तस्य स्थाने तकारादेशे सति स्थितिर्वर्तते नी दकार पुनः तकार, अग्रे अस्ति निष्ठा त प्रत्ययः। अयम् इति स्थितिः। तदनन्तरं किं भवति, इदं सूत्रं वर्तते दस्ति। दस्ति इति सूत्रं किं वदति, यः डुदाय दाने धातुः दकारादिः इगन्त उपसर्गस्य दीर्घः भवति, नि परि इत्यस्य उपसर्गस्य दीर्घः भवति। कदा भवति, दा धातोः यः तकारः वर्तते, दा धातोः यः तकारः वर्तते तस्मिन् तकारादौ उत्तरपदे परे सति नि द त इति स्थितिः। अत्र किं भवति, खरीचसूत्रेण दकारस्य आदिभूतस्य दकारस्य स्थाने अपि तकारः इत्युक्ते तकारत्रयम् अभवत्। अत्र तकारत्रये सति नि त त इत्यत्र किं भवति, दस्ति अनेन सूत्रेण। अस्य सूत्रस्य अर्थः इगन्त उपसर्गस्य दीर्घः, इगन्त उपसर्गस्य दीर्घः स्यात्। कदा, दा धातोः यः तकारादिः आदेशः वर्तते, दा धातोः यः तकारादिः आदेशः वर्तते तस्मिन् परतः इगन्त उपसर्गस्य दीर्घः भवति। अत्र यद्यपि किं वर्तते, आदेशः तकारादिः तु नासीत्, किन्तु खरीचसूत्रेण तस्य स्थाने तकारः जातः। इदानीं तस्य उपसर्गस्य दीर्घे सति रूपं भवति नीतः, नीतः, वीतः, परीतः इति रूपाणि भवन्ति। तान्ते आदेशः दीर्घत्वं, तकारान्तः यदि आदेशः स्वीक्रियेत चेत् अत्र दीर्घत्वं भवति इति अयं दोषः अत्र आयाति। अतः थान्तः आदेशः कर्तव्यः इति उक्तम् अत्र। ततोपि मया एतावत् स्पष्टतया न उक्तं, यतः साक्षात् डुदायदाने धातोः स्थाने
अयम् आदेशः न जातः। ये अत्र तु नित्यं प्रत्यं एतादृशी एव स्थितिरुक्ता, किन्तु दथ इत्यस्य तु प्रसङ्गः न आगतः अत्र। वयं किं कृतवन्तः, साक्षात् दा इत्यस्य स्थाने दत् अन्तिमस्य आकारस्य स्थाने तकारादेशं कृतवन्तः। दथ इति वयं न उत्थापितवन्तः। अहं किं वदामि भवन्तः जानन्ति वा? यदा दथ इति आदेशः भवति तदनन्तरं दोषस्य प्रसङ्गः उत्थापनीयः। इदानीं तु वयं दथ इति आदेशमेव न कृतवन्तः, साक्षात् दा इत्यस्य स्थाने एव तकारादेशं कृतवन्तः। अतः कथं तत्र दीर्घस्य प्रसङ्गः इति भवति अस्माकं शङ्का। अतः एतादृशमेव अस्माभिः चिन्तनं कर्तव्यं यत् डुदाय दाने धातु दत् आदेशः कर्तव्यः, तदनन्तरम् अच उपसर्गात्तः इति सूत्रेण पुनः तकारः एकः भवेत्। अस्तु, इदानीम् अहम् अस्मिन् समये एव दृष्टवान्, किन्तु ततोपि तावती स्पष्टता न जाता अस्ति अस्य सूत्रस्य। अहमेव सन्दिग्धः अस्मि अस्मिन् विषये बहुत्र, अतः ईषत् विचित्रता दृश्यते अत्र। एका शङ्का एषापि आगच्छति, अच उपसर्गात्तः इति पञ्चमनिर्देशः वर्तते, अतः अत्र अलोन्त्यस्य इति परिभाषा कथं प्रवर्तेत? अतः अत्र तस्मादित्युत्तरस्य इति परिभाषया अलोन्त्यस्य भाषायाः बाधः भवेत्। सा परिभाषा अत्र कथं प्रवर्तते इति शङ्का वर्तते, किन्तु ततोपि तस्मिन् स्थाने अपि आतो धातोः अकारान्त यो धातु तदन्तस्य लोपः अकारस्य लोपः तत्र भवति। तत्र पञ्चमनिर्देशः वर्तते वा? अलोन्तस्य कथं पञ्चमनिर्देशः अस्ति तत्र, आतो पञ्चमी इति धातु अपि। अतः किं तत्र वदति, आकारान्तस्य आकारान्तं यद् धातु स्वरूपं भसंज्ञकम् अङ्गं तस्य तदन्तस्य तस्य तत्र पञ्चम्यन्तं पदं नास्ति। आतः पञ्चम्यन्तं न वर्तते, आकारान्तो यो धातुः। तदन्तविधिर्भवतु नाम, किन्तु आकारात् परः यः धातुः अयम् अर्थः वर्तते वा? पूर्वनिमित्तं न वर्तते आकारः तत्र। यथा अत्र किं वर्तते, उपसर्गात् अजन्तात् उपसर्गात् परस्य डुदाय दाने इत्यस्य धातोः स्थाने किं स्यात्, तकार आदेशः स्यात् इति अत्र लिखितः वर्तते। दोदद् घोः इति सूत्रात् अनन्तरम् एतत् सूत्रं वर्तते। तदन्तविधि कथं तत्र का समस्या वर्तते? तत्र पञ्चमनिर्देशः नास्ति। किं तत्र वर्तते, षष्ठी अलोन्त्यस्य सूत्रस्य वृत्तिः का वर्तते? षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। षष्ठीनिर्दिष्टः तु वर्तते तत्र आदेशः आतो धातोः। आतो तत्र पञ्चमी नास्ति, पञ्चमी। उभये समाना विभक्तिर्वर्तते, उभय पदे। आतः अस्मिन् पदे या विभक्ति, धातोः तस्मिन् पदे अपि सा एव विभक्तिः। धातोः विशेषणं वर्तते तद्। भवान् एतत् इदानीं पूर्वं प्रश्नस्य उत्तरं यच्छतु, यत् धातोः अस्मिन् पदे का विभक्तिः? पञ्चमी। धातोः अपि पञ्चमी विभक्तिर्वर्तते। तर्हि धातोः पञ्चमी वर्तते, दीर्घः कुत्र तत्र तेन सूत्रेण आकारस्य लोपः कुत्र कर्तव्यः? धातुभूतस्य आकारस्य लोपः न वा? आकारान्तं यद् भसंज्ञम् अङ्गं वर्तते, धातुस्वरूपम् अङ्गं, तस्य लोपः कर्तव्यः वर्तते। तत्र पञ्चमी विभक्ति कथं? भवान् का विभक्तिं लिखितवान् अस्ति तत्? कां विभक्तिं लिखितवान्? अहं दृष्टवान् पञ्चमी विभक्ति तत्र। भवान् कां विभक्तिं लिखितवान् अस्ति? पश्यतु। अहं तन्न लिखितवान् तत्र विभक्ति एव न लिखिता भवता। षष्ठी विभक्तिर्वर्तते। षष्ठी आकारान्तो यो धातुस्तदन्तस्य भस्याङ्गस्य लोपः, तत्तु स्थानिर्वर्तते आकारान्तो धातुः। तदन्तविधि कैसे ये समझ का आवश्यकता तत्र? कथं न भविष्यति? षष्ठी निर्दिष्टः वर्तते आदेशः। लोप विधायकं यत् सूत्रं वर्तते आतो धातोः,
अस्मिन् सूत्रे षष्ठीनिर्देशः अस्ति न वा? अस्ति। षष्ठीविभक्ति घटितता यदि वर्तते तर्हि तत्र तदन्तविधिर्भवति। षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात्। यः षष्ठीनिर्दिष्टः वर्तते धातोः तस्य अन्तिमस्य अलः आकारस्य स्थाने लोपः स्यात्। यदा सप्तमीनिर्देशः वर्तते वा पञ्चमीनिर्देशः वर्तते तत्र भवति स्थानस्य परिवर्तनं। सप्तमीनिर्देशे पूर्वस्य स्थाने कार्यं कर्तव्यं भवति, पञ्चमीनिर्देशे परस्य स्थाने कार्यं कर्तव्यं भवति। अत्र वर्तते अचः उपसर्गात्तः। अचः उपसर्गात् इति पञ्चमनिर्देशः वर्तते। अकार अजन्तात् उपसर्गात् परस्य घुसंज्ञकस्य दा इति एतस्य धातोः स्थाने तकारादेशः स्यात् इति लिखितम्। यत्र दा इत्यस्य स्थाने तकारादेशः अजन्तात् उपसर्गात् परस्य, तर्हि अयम् आदेशः पञ्चमीनिर्दिष्टः वर्तते न वा? पञ्चमीनिर्देशात् पञ्चमीनिर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य गेयम् इति परिभाषानुसारेण डुदाय दाने धातोः आदिभूतः यः दकारः वर्तते तस्य स्थाने तकारादेशः स्यात्। तस्य स्थाने तकारादेशे सति किं भवति? ता इति भवति। दा इति अपसार्य तस्य स्थाने ता इति भवेत्। किन्तु तथैव न कृतः। अत्र अलोन्त्यस्य परिभाषा योजिता वर्तते। अलोन्त्यस्य परिभाषया दा इत्यस्य आकारस्य स्थाने तकारादेशः, ता धातुः आकारस्य स्थाने तकारादेशः। तदनन्तरं खरिच इति सूत्रं प्रयुक्तं, तेन दा धातोः अयं तकारादिः आदेशः वर्तते इति तत्र उक्तमस्ति। तकारादिः आदेशः। पुनः अहं सम्यक् चिन्तयित्वा अस्मिन् विषये वदामि, यतः अस्मिन् विषये ममैव किं तत्र वर्तते सन्देहः भवति। किं दो दद् घोः इति सूत्रप्रवृत्त्यनन्तरं तकारादेशः कर्तव्यः वा पूर्वम् एव तकारादेशः कर्तव्यः इति भवति अत्र सन्देहः। यतः सूत्रमहं पश्यन् अस्मि, दो दद् घोः सूत्रात् अनन्तरं वर्तते अच उपसर्गात्तः इति सूत्रम्। अस्मिन् सूत्रे दद् इत्यस्य अनुवर्तनं न दर्श्यते, वृत्तिर्नास्ति। साक्षात् दा इत्यस्य स्थाने एव तकारादेशः। अहं पूर्वमपि अनेनैव प्रकारेण चिन्तितवान् अस्मिन् विषये। ततोपि अस्मिन् समये एव ईषत् अन्तर्गत्वा विचारः कृतः, अतः समस्या उपस्थापिता। अन्यथा ईषत् स्पर्शं कृत्वा अग्रे गमने सति न कापि अत्र भवति शङ्का। किन्तु वयम् अन्तः प्रवेशं कृतवन्तः, अतः समस्या जाता। यदि दा इत्यस्य अन्तिमस्य स्थाने तकारादेशः, तदनन्तरं किं भवति? दा धातु अवशिष्टः दकारः, तस्य स्थाने अपि भवति तकारः खरीचस् इति सूत्रेण। खरीच इति सूत्रेण तकारादेशे सति दस्ति इति सूत्रेण इगन्त उपसर्गस्य दीर्घः स्यात्। डुदाय दाने धातोः यः तकारादिः आदेशः वर्तते तस्मिन् परे सति तकारादि आदेशः खरीच इति सूत्रं योजयित्वा भवति। तेन अत्र किं स्यात्? दीर्घः स्यात् इति अत्र उक्तम्। ततोपि अस्तु, अनन्तरमेव अहं सम्यक् प्रकारेण किं तत्र वर्तते, यदा बुद्धिः परिशुद्धा भवेत् तदा एव अहं सम्यक् प्रकारेण दृष्ट्वा जङ्गमवाण्याम् अहं पश्यामि तत्र सूत्राणि, किन्तु पुस्तकेषु दृष्ट्वा यः निस्सन्दिग्धः बोधः भवति तथैव न अत्र। तथा च मुक्तबुद्ध्या अहं न विचारितवान् अस्मि। केवलम् अस्मिन् सूत्रे वयम् अन्तः इदानीं प्रविष्टवन्तः, अतः अद्यतनीयः विचारः व्यर्थः इति अपि न वक्तुं शक्यते। अनन्तरं पुनः अहं वक्ष्यामि। अग्रे चलामः। वयं मोश्च इति सूत्रस्य विचारं वयं कृतवन्तः गतदिने। अग्रे क्षत्रिशाणचौ इति प्रत्ययौ विधानाय सूत्रम् अग्रिमं प्रवर्तते। लटः क्षत्रिशाणचाव प्रथमा समानाधिकरणे
लटः सत्री सानचाव प्रथमा समानाधिकरणे लटः इति षष्ठी विभक्ते एकवचनं, क्षत्रिशानचौ इति प्रथमा विभक्ते द्विवचनम्। अब प्रथमा समानाधिकरणे सप्तमी विभक्तेः एकवचनं। प्रथमा प्रत्ययग्रहणे तदन्तग्रहणं तदन्तविधिर्भवति। प्रथमया समानाधिकरणं प्रथमा समानाधिकरणं, प्रथमान्तेन समानाधिकरणं प्रथमा समानाधिकरणं, न प्रथमा समानाधिकरणमिति अप्रथमा समानाधिकरणं। समानाधिकरणम् इत्युक्ते ययोः द्वयोः पदयोः वाच्यं समानं वर्तते। द्वयोः पदयोः वाच्यार्थः समानः वर्तते। तथा नीलः घटः, पीतः पटः, अत्र किं भवति? पीतपदस्य पटपदस्य अर्थः एकः एव वर्तते। उभयोः एकः अर्थः भवति, तत्र समानाधिकरणता वर्तते। समानम् अधिकरणं नाम वाच्यं ययोः पदयोः वाच्यार्थः समानः वर्तते। किन्तु समानाधिकरणता भिन्नासु विभक्तिषु भवति। यथा पश्यन्तु हिंदी भाषायां जाने वाले बालक को देखो, जाने वाले बालक को देखो। इदानीं जाने वाला अत्र किं वर्तते? तस्य बालकस्य निर्देशः वर्तते। जाने वाले चैत्र को देखो, जाने वाला कः वर्तते? चैत्रः। चैत्रः तु चैत्रः अस्ति एव। उभयोः पदयोः अर्थः सपुरुष एव वर्तते। किन्तु अत्र का विभक्तिर्वर्तते? जाने वाले बालक को देखो, विभक्तिः का अस्ति? द्वितीया विभक्तिर्वर्तते। रामेण सह लक्ष्मणोऽपि गतः, अत्र तु न भवति, समानाधिकरणता न वर्तते। यथा देखने वाले बालक ने घट लाया, तो तत्रापि किं भवति? कर्तरी तृतीया विभक्तिर्भवेत्, किन्तु अस्ति तृतीयान्तं समानाधिकरणम्। दाशरथिना रामेण सह लक्ष्मणः वनं गतः, दाशरथिना रामेण सह लक्ष्मणः वनं गतः। दाशरथिना रामेण, अनयोः पदयोः अर्थभेदः वर्तते वा? उभयोः पदयोः अर्थः एकः एव वर्तते। तथैव किं वर्तते? चैत्राय ब्राह्मणाय धनं यच्छ, चैत्र यः ब्राह्मणः वर्तते तस्मै धनं यच्छ। अत्र उभयोः पदयोः अर्थः समानः वर्तते। यत्र उभयोः पदयोः अर्थः समानः वर्तते तत्र भवति समानाधिकरणता। तत्र किं वर्तते? समानाधिकरणता। तच्च समानाधिकरणं कुत्रचित् प्रथमान्तेन वर्तते। यथा दाशरथिना इत्यस्य समानाधिकरणता तृतीयान्तेन सह, ब्राह्मणाय इत्यस्य समानाधिकरणता चतुर्थ्यन्तेन सह। किन्तु कदाचित् किं भवति? प्रथमान्तेन सह अपि समानाधिकरणता वर्तते। वासुदेवः श्रीकृष्णः अर्जुनं प्रति गीताम् उपदेशितवान्। वासुदेवः श्रीकृष्णः, अत्र यः श्रीकृष्णः स एव वासुदेवः अस्ति न वा? यः वासुदेवः स श्रीकृष्णः, यः श्रीकृष्णः स वासुदेवः। उभयोः पदयोः अर्थः समानः वर्तते, अतः अत्र समानाधिकरणता वर्तते, समानाधिकरणता अस्ति। प्रथमान्त समानाधिकरणता एषा। किन्तु यत्र प्रथमान्त भिन्न समानाधिकरणं वर्तते, प्रथमान्त समानाधिकरणं नास्ति, अपि तु प्रथमान्त भिन्न समानाधिकरणं वर्तते। तत्र लट् लकारस्य स्थाने एतौ वा भवतः, एतौ कौ क्षत्रिशानचौ, लट् लकारस्य स्थाने एतौ उभौ आदेशौ स्यातां भवेताम् इति विधीयते सूत्रेण। यथा उदाहरणं वर्तते अत्र, पचन्तं चैत्रं पश्य, पकाने वाले चैत्र को देखो, पकाने वाला चैत्र।
अत्र पश्य इति क्रियायाः कर्मवाचकं पदं वर्तते चैत्रं, तस्य विशेषणं वर्तते पचन्तं। पचन्तम् इत्युक्ते पकाने वाला इति आसीत् अत्र। यः चैत्रः सम्प्रति पचति तं पश्य, यः पचति तं पश्य। इदानीं किं भवति, पचति इति लट् लकारान्तं यत् पदं, पचति इति लट् लकारान्तं यत् पदं, तस्य समानाधिकरणं केन सह वर्तते? चैत्रेण सह वर्तते। तच्चैत्रपदं किं विभक्त्यन्तम् अस्ति? द्वितीयान्तं वर्तते तच्चैत्रपदम्। इत्युक्ते लट् प्रत्ययान्तं यत् पचति इति पदं, तस्य समानाधिकरणं द्वितीयान्तेन सह वर्तते। तस्मिन् स्थले लट् लकारस्य स्थाने क्षत्री प्रत्ययः भवति। परस्मैपदे क्षत्री प्रत्ययः भवति, आत्मनेपदे शानच् प्रत्ययः भवति। अयं धातुः उभयपदी वर्तते, पच धातुः। अतः अस्य स्थाने परस्मैपदमपि भविष्यति, आत्मनेपदमपि भविष्यति। पच धातोः विहितः यः लट् लकारः, तस्य लट् लकारस्य स्थाने क्षत्री प्रत्यय कृते सति, क्षत्री प्रत्यय कृते सति किं भवति? पच अग्रे लट् लकारः आसीत्, इदानीं लट् लकारस्य स्थाने क्षत्री प्रत्ययं वयं कुर्मः। क्षत्री प्रत्यय कृते सति पच क्षत्री, क्षत्री प्रत्ययस्य अत् अवशिष्यते। शकारस्य इत् संज्ञा, ऋकारस्य इत् संज्ञा, अत् पच अत् इति स्थितिर्वर्तते। पच अत्, क्षत्री प्रत्ययः षित् वर्तते, कर्तर्थकः वर्तते क्षत्री प्रत्ययः। अतः कर्तरि शप् सूत्रेण मध्ये शप् विकरणं भवति। पच शप् अत् इति स्थितिः। तदनन्तरम् अतो गुणे इति सूत्रेण क्षत्री प्रत्ययस्य अकारः आदिभूतः आकारः शप् विकरणस्य च आकारः उभयोः स्थाने पररूपं भवति। पररूपे सति अत् इत्येव अवशिष्यते। पुनः पच् अत्, पचत् मेलने कृते सति किं भवति? पचत्। पचत् इति प्रातिपदिकम् इदानीं जातं। पचत् इति प्रातिपदिकस्य द्वितीया विभक्तौ एकवचने किं रूपं? पचत् इति प्रातिपदिकं प्रथमा विभक्तौ यथा सुप्रत्यय आगच्छति तदा क्षत्री प्रत्यय उगित् वर्तते। उगित्वात् किं भवति? उगितचां सर्वनामस्थाने धातोः सूत्रेण धातोः नुमागमः भवति। मिदचोन्त्यात् परः इति परिभाषानुसारेण अन्तिम अचः परः भवति। पचन्त् किं जातं? पचन्त्। अग्रे सु, सुप्रत्ययस्य सकारस्य हल्ग्याभ्यो दीर्घासुतिस्य पृक्तं हल् सूत्रेण लोपः भवति। संयोगान्तस्य लोपः सूत्रेण तकारस्य लोपः। प्रथमा विभक्ते एकवचनं पचन्, किं रूपं जातं? पचन्। पचन् पचन्तौ पचन्तः पचन्तं। द्वितीया विभक्तेः एकवचने पचन्तम् इति रूपं भवति। चैत्रं पश्य, तस्य चैत्रस्य विशेषणं पचन्तम्। अतः जो चैत्र पका रहा है उसको देखो, पकाने वाले चैत्र को देखो इति वाक्यमासीत्। तत्र चैत्रम् अनेन पदेन सह लट् प्रत्ययान्त लट् लकारान्तः यः पचति शब्दः वर्तते तस्य सामानाधिकरण्यमासीत्। उभयोः पदयोः अर्थः समानः आसीत्। तथा च चैत्रम् इति पदेन सह यत् समानाधिकरणं तत् किं विभक्त्यन्तं समानाधिकरणं? द्वितीयान्तं तत् समानाधिकरणं वर्तते। तेन कारणेन प्रथमान्त भिन्न समानाधिकरणत्वात् अत्र लट् लकारस्य स्थाने क्षत्री प्रत्ययः, क्षत्री प्रत्यये कृते सति उदाहरणं वर्तते पचन्तं चैत्रं पश्य, गच्छन्तं बालकं पश्य, स्मर। किमपि अन्यत् उदाहरणम् अस्य भवितुं शक्नुवन्ति। उदाहरणानि भवितुं शक्नुवन्ति अस्य। पठन्तं बालकं विघ्नं मा कुरु इति
अनेन प्रकारेण उदाहरणानि वर्तन्ते। अस्य सूत्रस्य अर्थं ज्ञातवन्तः भवन्तः? अग्रे केवलं वयं क्षत्रिप्रत्ययस्य विचारं कृतवन्तः। अत्रापि सप्तसु विभक्तिषु अस्य विचारः कर्तव्यः। पचन् पचन्तौ पचन्तः पचन्तं पचन्तौ पचतः पचता पचद्भ्यां पचद्भिः पचते पचद्भ्यां पचद्भ्यः पचतः पचद्भ्यां पचद्भ्यः पचतः पचतुः पचतां पचति पचतुः पतस्सु हे पचन् हे पचन्तौ हे पचन्तः। अयं तु भ्वादिगणस्य धातुर्वर्तते। एतादृशानि रूपाणि। अदादिगणस्य अदन् अदन्तौ अदन्तः। जुहोत्यादिगणे हु दानादानयो धातुर्वर्तते। तत्र क्षत्रिप्रत्यये कृते सति हु अत् इति स्थितिः। हु अत् तत्र क्षत्रिप्रत्ययः षित् वर्तते। षित् प्रत्ययत्वात् तत्रापि शप् भवति। शपः स्थाने श्लुः इत्युक्ते श्लु शब्देन अदर्शनम्। तस्मिन् परे सति श्लौ च इति सूत्रेण द्वित्वं भवति। जुहु अत् तदनन्तरं किं भवति? क्षत्रिप्रत्ययः सार्वधातुकं वर्तते किन्तु अपित् सार्वधातुकम्, अतः तत्र गुणः न भवति। तर्हि किं भवति? जुहु अत् इति स्थितौ अत्र यणादेशयो भवति। यद्यपि अचिष्णु धातु भ्रुवां योरि अङ्गु वङ्गौ सूत्रेण वङ्गादेशः प्राप्तः, किन्तु हुष्णुभोः सार्वधातुके इति सूत्रेण अत्र यणादेशे सति जुह्वत् इति रूपं भवति। प्रातिपदिकं किं? जुह्वत्। तदनन्तरं जुह्वन् जुह्वन्तौ जुह्वन्तः जुह्वन्तं जुह्वन्तौ जुह्वतः। अनेन जुहोत्यादि गणे क्षत्रिप्रत्ययान्तस्य रूपाणि भवन्ति। दिवादिगणे दिव्यन् दिव्यन्तौ दिव्यन्तः। स्वादिगणे धातुर्वर्तते सु, अत्र श्नु विकरणं भविष्यति सुनु। अग्रेयात् क्षत्रिप्रत्यये परे सति शप् विकरणं, तस्य स्थाने तु श्नु जातमस्ति सुनु। अग्रे अस्ति अत्, सुनु अत्। गुणः न भवति, क्षत्रिप्रत्यये अपित् वर्तते। अतः किं भवति अत्र? सुनु अत् हुष्णुवोः सार्वधातुके। अनेनैव सूत्रेण अत्रापि यनादेशे सति सुन्वत् इति प्रातिपदिकं सुन्वन् सुन्वन्तौ सुन्वन्तः इति भवति स्वादिगणे। तदनन्तरं तुदादिगणः वर्तते। तुदादिगणे तुद धातुर्वर्तते तुदन् तुदन्तौ तुदन्तः तुदादि। तदनन्तरं वर्तते रुधादिगणः। धातुर्वर्तते रुध, यथा तत्र श्नं विकरणं भवति रुणध्। अग्रे वर्तते अत्, अत्र क्षत्रिप्रत्यये ङित् वर्तते। अतः किं भवति? श्नसो रल्लोपः सूत्रेण श्नम् इत्यस्य आकारस्य लोपः भवति। रुन्ध् रुन्ध् अत् रुन्ध् अत् रुन्धत् रुन्धन् रुन्धन्तौ रुन्धन्तः इति रुधादिगणे। तदनन्तरं वर्तते तणादिगणः। तणधातुर्वर्तते उ विकरणं तनु अत्। अत्र भवति यणादेशः इको यनचि सूत्रेण तन्वन् तन्वन्तौ तन्वन्तः। तदनन्तरं क्रियादिगणः वर्तते। धातुर्वर्तते क्री, विकरणं भवति श्ना क्री श्ना। अग्रे अस्ति क्षत्रिप्रत्ययः। क्षत्रिप्रत्यये ङित् वर्तते, अतः किं भवति? श्नाभ्यस्तयोरातः इति सूत्रेण आकारस्य लोपः भवति। लोपे सति क्रीण् अत् क्रीणत् क्रीडन् क्रीडन्तौ क्रीडन्तः क्रीडन्तं क्रीडन्तौ क्रीडतः। अनेन प्रकारेण चोरयन् चोरयन्तौ चोरयन्तः। दशसु लकारेषु क्षत्रिप्रत्ययान्तानि कीदृशानि रूपाणि भवन्ति? अस्य विचारः कर्तव्यः। केवलं यत् उदाहरणमागतं तस्यैव विचारं कृत्वा अग्रे गमनं न भवति चिन्तनं। शुद्धश्रवणं वर्तते। पच धातोः शानच् प्रत्यये कृते सति, पच धातोः शानच् प्रत्यये कृते सति कीदृशानि रूपाणि? उदाहरणमेतदेव। पकाने वाले चैत्र को देखो, पचति पचते इदानीं वर्तते। आत्मनेपदस्य स्थाने शानच् आदेशः कर्तव्यः। अतः
तस्य आत्मनेपदसंज्ञा भवति, अतः आत्मनेपदात् धातोः एव भवति शानच्। पच धातुर्वर्तते, लट्लकारस्य स्थाने शानच् आदेशे सति पच शानच्। शानच् इत्यस्य किम् अवशिष्यते? आन्। आन। पच आन। आन। आन इति परे सति अत्रापि किं भवति? कर्तरि शप् इति सूत्रेण शप् भवति। पच अ आन इति स्थितिः। पच अ आन। पच इदानीम् अदन्तम् अङ्गं वर्तते। शप् विकरणं योजयित्वा पच इति अङ्गम् अदन्तम् अग्रे शानच् प्रत्ययः वर्तते। इदानीम् अदन्ताङ्गस्य मुख आगम विधानाय सूत्रम् अग्रिमं प्रवर्तते। आने मुख। आने सप्तमी विभक्तेः एकवचनं, मुख इति प्रथमा विभक्ते एकवचनम्। अदन्ताङ्गस्य मुखागमः स्यात्। अदन्तं यदङ्गं तस्य मुख इति आगमः स्यात्। कदा? आने परे सति। आने शानच् प्रत्ययस्य अवशिष्टः य आन वर्तते, तस्मिन् परे सति अदन्ताङ्गस्य मुख आगमः स्यात्। मुख आद्यन्त उटकितो सूत्रेण अदन्ताङ्गस्य अन्ते भवति अयं मुख। मुख आगमे सति किं भवति? स्थितिः का भविष्यति? पचते पचते पच मुख आन्। मुख मुख इत्यस्य केवलं मकार अवशिष्यते। पचम आन। पचम आन। इदानीम् आ इत्यस्य आकारस्य मकारेण सह योजनायां कृतौ सत्यां किं भवति? पचमान। पचमान। अस्य द्वितीया विभक्तेः एकवचने भवति पचमानं चैत्रं पचमानं चैत्रं पश्य। अत्रापि बहुभिः सूक्ष्मता वर्तते। यदि भवन्तः विचारं करिष्यन्ति चेत् द्वितीया प्रथमान्त भिन्नेन सह समानाधिकरणं, किन्तु तत्रापि द्वितीया विभक्ते एकवचने समानाधिकरणं, द्विवचने समानाधिकरणं, बहुवचने समानाधिकरणं तत्र दृष्ट्वा एव पचन्तं चैत्रं पश्य, पचन्तौ बालकौ पश्य, पचतः पुरुषान् पश्य इति द्वितीयान्तस्य एकवचनान्तेन सह समानाधिकरणं, द्वितीयान्तस्यापि द्विवचनान्तेन, द्वितीया विभक्तेः द्विवचनान्तेन सह समानाधिकरणं, द्वितीया विभक्तेः बहुवचनान्तेन सह समानाधिकरणं। पचमानं चैत्रं पश्य, पचमानौ चैत्रौ पश्य, पचमानान् चैत्रान् पश्य, पचमानेन चैत्रेण सह मा क्रीड, पचमानाभ्यां चैत्राभ्यां सह मा गच्छ, पचमानैः चैत्रैः इदं भोजनं निर्मितम्। एतद् दृष्ट्वा कुत्र का विभक्तिर्भवति, तेन विभक्त्यन्तेन सह कथं लट् लकारान्तस्य एकार्थबोधकत्वम् इति विचार्य तत्र क्षत्रिशानचौ इति आदेशो भवतः पचमानं चैत्रं पश्य अभवत्। अग्रे अत्र शंका उत्थाप्यते ग्रंथकारेण एव, लटः क्षत्रिशानचाव प्रथमा समानाधिकरणे इत्यस्मिन् सूत्रे लट् इति पदम् उपरिष्टात् आगच्छति। वर्तमाने लट् इति सूत्रात् वर्तमाने लट् अस्य सूत्रस्य पूर्वं सूत्रं वर्तते। लटः क्षत्रिशानुचा व प्रथमा समानाधिकरणे इत्यस्मात् सूत्रात् प्राक्तनं सूत्रं वर्तते वर्तमाने लट् इति। तस्मात् सूत्रात् एव लट् इति पदम् अनुवर्तते चेत् पुनः प्रकृतसूत्रे लटः इति षष्ठ्यन्तपदस्य ग्रहणस्य का आवश्यकता? विभक्ति विपर्यासेन तस्यैव अत्र अर्थावबोधः शक्यः आसीत्। किमर्थं पुनः लट् इति पदस्य उच्चारणम् उच्यते? अत्र लट् इति अनुवर्तमाने, लट् इति पदम् अनुवर्तते। तस्मिन् अनुवर्तमाने सति, तस्मिन् वर्तमाने सति, विद्यमाने सत्यपि पुनः लट् ग्रहणात् पाणिनि महर्षिणा पुनः लट् इति पदं गृहीतम्।
तस्मात् प्रथमा समानाधिकरण्ये अपि क्वचित् प्रथमान्त समानाधिकरण्ये सत्यपि प्रथमान्तेन सह समानाधिकरणत्वे अपि कदाचित् भवत्येव शत्रीशानचौ आदेशौ इति अनेन सूच्यते। कुत्रचित् भवति प्रथमान्तेन समानाधिकरणेन प्रथमान्ते समानाधिकरणे सत्यपि शत्रीशानचौ आदेशौ। यथा उदाहरणम् अत्र दत्तं सन् द्विजः विद्यमानः ब्राह्मणः विद्यमानः वर्तमानः इति वयं प्रयोगं कुर्मः न वा? सन् द्विजः विद्यमानः ब्राह्मणः। अत्र अस्ति ब्राह्मणः लट् लकारान्तः यः अस् धातुर्वर्तते तस्य केन सह समानाधिकरणता अस्ति? द्विजः इति प्रथमान्तेन समानाधिकरणता वर्तते। अतः अत्र शत्रिप्रत्ययः न भवेत्। वस्तुदृष्ट्या शत्रिप्रत्ययः न भवेत्। प्रथमान्त भिन्नेन सह समानाधिकरणं नास्ति। अतः ततोपि कुत्रचित् प्रथमान्त समानाधिकरणेन सह अपि भवत्येव शत्रीशानचौ प्रत्ययौ पुनर्लट् ग्रहण सामर्थ्येन। पाणिनि महर्षिः ज्ञात्वा पुनर्लट् उच्चारितवान्। तेन उच्चारणेन पाणिनि महर्षिः किमपि सूचयति। अस्माकं बुद्धौ आगच्छति पदं व्यर्थं किं पाणिनि महर्षिः न जानाति वा? ज्ञात्वा इमं प्रयोगं पाणिनि महर्षिः करोति। तेन सूचितं भवति यत् कुत्रचित् प्रथमान्ते समानाधिकरणे सत्यपि प्रथमान्तेन समानाधिकरणे सत्यपि भवत्येव शत्रीशानचौ आदेशौ अभवत्। इदानीं विदधातोः शत्रिप्रत्यये कृते सति तस्य शत्रिप्रत्ययस्य स्थाने विकल्पेन वसु आदेश विधानाय सूत्रम् अग्रिमं प्रवर्तते। विदेः शत्रुर्वसुः विदेः शत्रुवसुः विदेः विदेः शत्रुर्वसुः इदानीम् उच्चारयसि वा? कुत्र अटसि तावत्? दो बार विदेः पंचमी विभक्ते एकवचनं, शतुः षष्ठी विभक्तेः एकवचनं, वसुः इति प्रथमा विभक्ते एकवचनं। विदेः विदधातोः परस्य शत्रिप्रत्ययस्य स्थाने वसुः आदेशः वा स्यात्। विकल्पेन वसुः आदेशः स्यात्। शतुः इत्यत्र प्रातिपदिकं किम्? शतुर् प्रातिपदिकं किम् अत्र? शतुर्। सत् प्रातिपदिक। कथम् एकाग्रतया न श्रवणं क्रियते? कस्य स्थाने वसुरादेश विधीयते? विद् धातोः स्थाने। विदः धातोः परस्य पंचमे शत्रिप्रत्ययस्य स्थाने वसुः आदेशः वा स्यात्। विकल्पेन वसुरादेशः भवति। कस्य स्थाने भवति? कस्य स्थाने भवति? विद धातोः परस्य शत्रिप्रत्ययस्य स्थाने विकल्पेन वसुः इति आदेशः स्यात्। तर्हि इदानीम् अहं पृच्छामि वसुरादेशः कस्य स्थाने भवति? शत्रिप्रत्ययस्य स्थाने भवति। इति किं कठिनः प्रश्नः अस्ति वा? बुद्धिपूर्वकं शृण्वन्ति चेत् कठिनता कथम्? शत्रिप्रत्ययस्य स्थाने तर्हि तत्र प्रातिपदिकं किं वर्तते? शत्रि इति प्रातिपदिकं वर्तते। शत्रि प्रत्ययस्य स्थाने कः आदेशः? शत्रि प्रत्ययस्य स्थाने कः आदेशः? शत्रुवसु आदेशः। शत्रुवसु आदेश एतावत् सम्पूर्णः आदेशः वर्तते वा? अस्मिन् सूत्रे स्थानी कः वर्तते? आदेशः कः वर्तते? वदन्तु।
सत्रिस्थानी हम्म। शत्रुवशु आदेश क्षत्री कुत्र वर्तते तर्हि? सतु शतुः यदि शतुः। स्थानी वर्तते। नहीं नहीं हम्म। सतु हाँ स्थानी। सतु स्थानी हाँ, आदेशः उसके- वस- शत्रुवशु स्थानी हम्म। वेते प्लस अच्छा वेते प्लस किं कथं भवन्तः न जानन्ति वा? षष्ठ्यन्तं स्थानी भवति, प्रथमान्तः आदेशः आगमो वा वर्तते, तत्र वसु पदद्वयम् आदेशः एकं पदं वर्तते वा? किं लिखितवान्? सतु स्थानी वर्तते और वसुरादेश। वसु आदेश क्षत्रिप्रत्ययस्य स्थाने वसुः आदेशः भवति। ने क्षत्री इति प्रातिपदिकं वर्तते। ने क्षत्रिप्रत्ययस्य प्रातिपदिकस्य वसुः षष्ठी भक्ते एकवचने रूपं भवति शतुः। जे पितृ इति प्रातिपदिकस्य षष्ठी भक्तौ एकवचने किं रूपं? पितुः पितुः, मातुः, भ्रातुः ने भवति न वा? ने हाँ। हा? तर्हि अत्र किं प्रातिपदिकं वर्तते शतुः इत्यत्र? सत्रि प्रातिपदिक ज्ञायते? हाँ। हा। क्षत्रिप्रत्ययस्य स्थाने विकल्पेन वसुरादेशः स्यात्। स्यात्। वेत्तेः परस्य विदधातोः परस्य परः विहितः यः क्षत्रिप्रत्ययः जे तस्य क्षत्रिप्रत्ययस्य स्थाने वसु विकल्पेन वसुरादेशः स्यात्। स्यात् इति सूत्रेण विकल्पेन वसुरादेशः विधीयते। जे हम्म। तर्हि यस्मिन् पक्षे वसुरादेशः भवति तस्य पक्षस्य विचारं यदि वयं कुर्मः जे तदा विद् वसु वसु। वर्तते अग्रे वसु वसु प्रत्ययस्य वस् अवशिष्यते वस् विद् वस् वस् अन्यत् किमपि कार्यमत्र न कर्तव्यमस्ति। हम्म। यद्यपि ईडागमः अस्तु प्राप्तः अदादिगणीयः यः विद् धातुः स तु सेट् वर्तते। दान्तेषु अद् क्षिद् खिद् छिद् तुद् नुद् पद्यभिद् विद्यति विनद् विन्द इति अत्र ईडागमः निषिद्धः, किन्तु अदादिगणे यः विद् धातुर्वर्तते स तु सेट् अस्ति। अतः अत्र ईडागमः प्राप्तः न वा? जे विद् वस् जे वस् इति प्रत्ययः सार्वधातुकार्धातुकः वा? वस् हा? अर्धात्। अस्ति अयं सार्वधातुकप्रत्ययस्य स्थाने, हम्म। किन्तु अयं प्रत्ययः वर्तते अर्धात्। वसु इति प्रत्ययः वर्तते न वा? हाँ, यदि प्रत्ययस्थाने। हाँ आदेशः स्थानिवत् भवेत् इति दृष्ट्या क्षत्रिप्रत्ययस्य स्थानीभूतः यः आदेशः तत्रापि सार्वधातुकत्वम् आगच्छेत् चेत् नास्ति अत्र ईडागमस्य प्रसङ्गः। जे यद्यपि ईडागमस्य प्राप्तिः अपि ततोपि नेड् वशीकृति इति सूत्रेण निषेधः तु भवत्येव, जे किन्तु तदेव समाधानं साधु वर्तते यत् सार्वधातुकत्वधर्मः अत्र वसु प्रत्यये आगच्छेत् एव। सार्वधातुकत्वधर्मः हम्म। अस्य प्राप्तिः अत्र भवेत् एव। जे विद् वस् वस् प्रातिपदिकं किं भवति? विद् वस् प्रातिपदिकं वर्तते विद्वस्। प्रथमायाः एकवचने सुप्रत्ययः आगच्छति। वसु प्रत्ययः अपि उगित् वर्तते। उगितचां सर्वनामस्थाने धातु धातोः सूत्रेण नुमागमः भवति। विद्वंस् अग्रे सु शान्तसंयोगः वर्तते। शान्तमहतः संयोगस्य दीर्घः भवति। विद्वांस् सु हल्ग्याभ्यो दीर्घः सुतिस्य प्रकृतं हल् संयोगान्तस्य लोपः। विद्वान् किं भवति? विद्वान् विद्वान् ज्ञातवान् विद्वान् इति रूपं। विद्वान् जानाति स विद्वान् भविष्यति, अन्यथा किम्? मूर्खादिराज एव तिष्ठति। विद्वान् अग्रे विद्वांसौ विद्वांसः विद्वांसं विद्वांसौ विदुषः विदुषः। अत्र सम्प्रसारणं भवति, वसोः सम्प्रसारणं। विदुषा विद्वद्भ्यां वसु स्रंसु ध्वंसु नुडहां विद्वद्भ्यां विद्वद्भिः विदुषे विद्वद्भ्यां विद्वद्भ्यः विदुषः विद्वद्भ्यः विदुषः विदुषोः विदुषां विदुषी विदुषोः विद्वत्सु। हे विद्वन् हे विद्वांसौ। हे विद्वांसः हाँ, वसुरादेशपक्षे एतादृशानि रूपाणि भवन्ति। वसुरादेशाभावपक्षे विद् विद् अग्रे क्षत्रिप्रत्ययः। क्षत्रिप्रत्ययस्य अत् अवशिष्यते। विदत् विदत् प्रातिपदिकं किं भवति? विदत्। अत्र गुणस्तु प्राप्तः, किन्तु क्षत्रिप्रत्ययः
गित् वर्तते, अपित् सार्वधातुकं वर्तते, अतः अत्र न भवति। उगन्तलघुपदस्य च सूत्रेण गुणः। अनेनैव विचारेण अस्माभिः एतदपि चिन्तनीयं, विद्वस् इत्यत्र गुणस्तु प्राप्तः। यदि आर्धातुकत्वं वर्तते चेत् गुणः तु भवेदेव, किन्तु गुणः न कृतः इत्युक्ते वस् अस्मिन् प्रत्यये सार्वधातुकत्वम् आनीतम् आगतम्। तच्च सार्वधातुकम् अपित् सार्वधातुकं वर्तते, वसुप्रत्ययः अपित् सार्वधातुकः, अतः गुणः न अभवत्। सार्वधातुकमपित् सूत्रेण गित्वत्वात् गितः अभवत्। विदत् अत्रापि क्षत्रिप्रत्यय अपित् सार्वधातुकं धातुकः, गुणः न भवति। विदत् प्रातिपदिकं, विदन् विदन्तौ विदन्तः, विदन्तं विदन्तौ विदतः विदता विदद्भ्यां विदद्भिः विदते विदद्भ्यां विदद्भ्यः विदतः विदद्भ्यां विदद्भ्यः विदतः विदतोः विदतां विदति विदतोः। भवान् विदन् अस्ति, भवान् विद्वान् अस्ति, अत्र कः भेदः? न कोऽपि भेदः वर्तते अत्र। विदन् विद्वान् उभयत्र अर्थसमानः वर्तते। भवान् वेत्ति, भवान् विद्वान्, भवान् विदन्, त्रिषु वाक्येषु अर्थभेदः न वर्तते। विदन् भी कह सकते। एतौ यौ शत्रिशाणचौ प्रत्ययौ तयोः नामकरणाय अग्रिमं सूत्रं प्रवर्तते। यथा तक् तवतु अनयोः प्रत्यययोः किं नाम वर्तते? निष्ठा इति नाम वर्तते। तथैव अनयोः सत् इति नामकरणाय सूत्रं वर्तते तौ सत्। तौ प्रथमा विभक्ते द्विवचनं, सत् इति प्रथमा विभक्तेः एकवचनं। तौ तौ कौ तौ शत्रिशाणचौ सत्संज्ञौ स्तः। तौ उभौ शत्रिशाणचौ प्रत्ययौ सत्संज्ञकौ भवतः। शत्रि प्रत्ययस्य नाम वर्तते सत्, शाणच प्रत्ययस्य नाम वर्तते सत्। नामकरणस्य किं प्रयोजनं? संज्ञायाः किं प्रयोजनं वर्तते? तर्हि अस्याः संज्ञायाः स्वयं पाणिनिमहर्षिः एव प्रयोगं करोति। लृटः सद्वा, लृटः षष्ठी विभक्ते एकवचनं, सत् इति प्रथमा विभक्ते एकवचनं, वा इति अव्ययम्। लृट् लकारस्य स्थाने विकल्पेन सत्संज्ञकौ प्रत्ययौ स्तः। सत्संज्ञकौ प्रत्ययौ, सत् इत्युक्ते शत्रिशाणचौ प्रत्ययौ भवतः लृट् लकारस्य स्थाने। वा इति विभाषा वर्तते, किन्तु इयं विभाषा व्यवस्थितविभाषा। इयम् एषा विभाषा कीदृशी वर्तते? व्यवस्थितविभाषा। व्यवस्था सञ्जाता अस्याः सा व्यवस्थिता। इत्युक्ते इयं विभाषा एतादृशी भवति, कुत्रचित् नित्यमेव शत्रिशाणचौ आदेशौ भवतः लृट् लकारस्य स्थाने, कुत्रचित् विकल्पेन भवतः, कुत्रचित् न अपि भवतः। व्यवस्थितविभाषा एतादृशी भवति। यथा बहुलता वर्तते न वा, तादृशी एव वर्तते एषा विभाषा, व्यवस्थितविभाषा। कुत्रचित् नित्यमेव आदेशः कर्तव्यः भवति, यद्यपि विकल्पः वर्तते ततोपि कुत्रचित् नित्यमेव आदेशः भवति, कुत्रचित् न एव भवति, कुत्रचित् विकल्पेन भवति। सा या विभाषा सा व्यवस्थितविभाषा। व्यवस्थितविभाषा वर्तते। तेन किं भवति? कस्मिंचित् स्थले लृट् लकारस्य स्थाने नित्यमेव शत्रिशाणचौ प्रत्ययौ भवतः। कुत्र भवतः? कस्मिन् स्थले नित्यमेव एतौ आदेशो भवतः लृट् लकारस्य स्थाने? उच्यते तेन अप्रथमा समानाधिकरणे। अप्रथमा समानाधिकरणे, प्रथमान्त भिन्नेन सह समानाधिकरणत्वे सति। यदा प्रथमान्त भिन्नेन सह समानाधिकरणत्वं वर्तते तत्र नित्यमेव लृट् लकारस्य स्थाने शत्रिशाणचौ प्रत्ययौ भवतः। तथा च प्रत्ययोत्तरपदयोः प्रत्ययः परे वर्तते, उत्तरपदं परे वर्तते, संबोधनं कर्तव्यम् अस्ति, अथवा लक्षणहेतोः लक्षणस्य बोधनं कर्तव्यं, हेतोः बोधनं कर्तव्यं, तस्मिन् स्थले एतेषु
स्थलेषु लृट् लकारस्य स्थाने नित्यमेव शत्रिशाणचौ प्रत्ययौ भवतः। कुत्र कुत्र? प्रथमान्त भिन्नेन सह समानाधिकरणत्वे सति, प्रत्यये परे सति, उत्तरपदे परे सति, संबोधनं कर्तव्यं चेत् अथवा लक्षणस्य बोधनं कर्तव्यमस्ति, हेतोश्च वा बोधनं कर्तव्यं, तदा लृट् लकारस्य स्थाने नित्यम् एव शत्रिशाणचौ प्रत्ययौ भवतः। अस्य शीघ्रतया उदाहरणं दृष्ट्वा वयम् अत्रैव तिष्ठामः, विरमामः। उदाहरणं दत्तं। प्रथमान्त भिन्नस्य उदाहरणं। करिष्यमाणं चैत्रं पश्य, करिष्यन्तं चैत्रं पश्य, करिष्यमाणं चैत्रं पश्य। यः पठनं करिष्यति तं चैत्रं पश्य। यः चैत्रः पठनं करिष्यति तं चैत्रं पश्य। अत्र किं वर्तते? लृट् लकारस्य चैत्र इति द्वितीयान्तेन पदेन सह समानाधिकरणत्वम् अस्ति। यः पठनं करिष्यति तं, करिष्यति तं, उभयोः एकार्थः वर्तते, समानार्थः वर्तते। लृट् लकारस्य समानार्थता केन सह वर्तते? चैत्रेण सह। चैत्रम् इति द्वितीयान्तेन सह समानाधिकरणता वर्तते। तत्र किं भवति? लृट् लकारस्य स्थाने नित्यमेव शत्रिशाणचौ प्रत्ययो भवतः। शत्रि प्रत्यय कृते सति लृट् लकारस्य स्थाने शत्रि प्रत्यय भवति। एकाग्रीभूय शृणुतु। शत्रि प्रत्यय कृते सति लृट् लकारस्य स्थाने शत्रि प्रत्ययस्य अत् अवशिष्यते। लृट् लकारे परे सति स्यतासि लृलिटोः सूत्रेण स्य भवति। क्री धातुर्वर्तते। स्य कृते सति अत्र इडागमकरणाय सूत्रं किं वर्तते? रिद्धनः से इति सूत्रेण इडागमः भवति। सार्वधातुकार धातुके सूत्रेण गुणः भवति। आदेशप्रत्यययोः करिष्य किमभवत्? करिष्य। अग्रे प्रत्यय वर्तते शत्रि प्रत्यय। लृट् लकारस्य स्थाने शत्रि प्रत्ययः। करिष्य अथ, करिष्य अथ, अतो गुणे सूत्रेण पररूपे कृते सति करिष्यत्, करिष्यत्। अस्य रूपाणि कीदृशानि भविष्यन्ति? पुल्लिङ्गे करिष्यन्, करिष्यन्तौ, करिष्यन्तः, करिष्यन्तं, करिष्यन्तौ, करिष्यतः, करिष्यता। तत्र करिष्यन्तं चैत्रं, करिष्यन्तं चैत्रं पश्य। अत्र नित्यमेव भवति प्रयोगः। लृट् लकारस्य स्थाने नित्यमेव शत्रि प्रत्यय भवति, शाणच प्रत्ययः वा भवति। करिष्यमाणं चैत्रं पश्य। शाणच प्रत्यय कृते सति किं भवति? करिष्यमाणं चैत्रं पश्य अभवत्। इदानीं प्रत्यये परे सति, उत्तरपदे परे सति, एतेषां सर्वेषाम् उदाहरणानि दातव्यानि, टिप्पणीकारेण दत्तानि सन्ति। द्विक्रमाङ्के, द्विक्रमाङ्कस्य या टिप्पणी तस्यां पश्यन्तु। प्रत्यये परे सति करिष्यतः अपत्यं, करिष्यतः अपत्यं, करिष्यत् इति शब्दात् अपत्ये अर्थे अणप्रत्यये कृते सति तस्यापत्यम् इति सूत्रेण अणप्रत्यये विहिते सति अणप्रत्ययः यदा परिवर्तते तदा किं भवति? शत्रिपा। अत्र लृट् लकारस्य स्थाने नित्यमेव शत्रिशाणच प्रत्ययौ भवतः इति। करिष्यतः अपत्यं, करिष्यत् अग्रे अणवर्त, करिष्यत् ngस् अण इति अलौकिक विग्रहः भवति। अत्र सम्पूर्णस्य प्रातिपदिक संज्ञा भवति। प्रातिपदिक अवयवभूतस्य सुप प्रत्ययस्य लुक् भवति सुपो धातु प्रातिपदिकयोः। करिष्यत् अण, अण प्रत्ययस्य अकारः अवशिष्यते। तद्धितेष्व चामादेः सूत्रेण आदिवृद्धिर्भवति। कारिष्यत किं रूपं, किं प्रातिपदिकं सिद्ध्यति? कारिष्यत। प्रथमा विभक्ते एकवचने कारिष्यतः, करिष्यतः अपत्यम् इत्युक्ते यः करिष्यति तस्य अपत्यम्, यः कार्यं करिष्यति तस्य अपत्यम्। तत्र
उत्तरपदे किं प्रत्यये परे सति जी नित्यमेव शत्री सत्यं। प्रत्यय अत्र और भवति इति सानच् प्रदर्शितम् सानच् अपि आशानच् अपि कारिष्यमाणः इति भविष्यति तत्र जी। कारिष्यमाण करिष्यमाणस्य अपत्यं कारिष्यमाण कारिष्यमाणः उत्तरपदे परे सति करिष्यद् भक्तिः करिष्यद् भक्ति भक्तिः करिष्यति भक्तिः करिष्यति भक्ति। प्रथमान्त समानाधिकरणं यथा वर्तते जी वा तथैव किं कर्तव्यं करिष्यतः भक्तिः यः करिष्यति तस्य तस्य भक्तिः भक्ति षष्ठी समासे हम्म। भक्ति इति उत्तरपदं परे वर्तते जी तत्र नित्यमेव शत्री शानचौ आदेशो भवतः जी शत्रिप्रत्यये कृते सति करिष्यद् भक्ति इति भवति करिष्यद् भक्तिः करने वाले की भक्ति यः एतत् कार्यं करिष्यति तस्य भक्तिः जी तस्य भक्तिं पश्य करिष्यद् भक्तिः संबोधने नित्यमेव शत्रुप्रत्ययः उदाहरणं दीयते हे करिष्यन् जी हे करिष्यन् हे हे करने करिष्यमाण वाले सानच् हे करिष्यमाण हे करिष्यमाण नहीं उत्तर पद गुरुजी करिष्यमाण भक्ति हाँ तत्र तत्र भवति करिष्यमाण भक्तिः करिष्यमाणस्य भक्तिः करिष्यमाण भक्तिः लक्षण अर्थे गम्यमाने सति उदाहरणं वर्तते शैष्यमाणाः भोक्ष्यन्ते यवनाः अत्र तु अर्जयिष्यन् वसति इति उदाहरणं दत्तं जी हेतोः उदाहरणम् अत्र जी दत्तमस्ति जी अर्जयिष्यन् वसति नगरे नगरे किमर्थं निवसति अर्जयिष्यन् अर्जनस्य हेतोः वसति ऋषिकेशे किमर्थं निवसति पठनस्य पठिष्यन् वसति ऋषिकेशे भण्डारां भोक्ष्यन् वसति ऋषिकेशे ये अपि वर्तते केचन शूराः तेषामेव संख्या अधिका वर्तते जी अर्जयिष्यन् वसति नगरे नगरे अत्र हेतु अर्जनं हेतुः वर्तते हेतोः बोधने कर्तव्ये सति किं भवति लृट् लकारस्य स्थाने नित्यमेव शत्रुशानचौ प्रत्ययौ भवतः उदाहरणम् अर्जयिष्यन् इत्यत्र नित्यमेव शत्रुप्रत्ययः लक्षण हेतु एक ही है लक्षणस्य भिन्नः लक्षणम् इत्युक्ते भवति ज्ञापकं क्रियायाः ज्ञापकं उसका उदाहरण क्या बोले आप शैष्यमाणाः भोक्ष्यन्ते यवनाः शैष्यमाणाः भोक्ष्यन्ते यवनाः शैष्य शैष्य श प्रथमा श तालव्यः वर्तते अपरः मूर्धन्यः वर्तते शैष्यमाणाः भोक्ष्यन्ते यवनाः यवनानां लक्षणं वर्तते ये शयनं कृत्वा कृत्वा खादन्ति ते एव यवनाः शैष्यमाणाः भोक्ष्यन्ते यवनाः तेषां क्रिया एव यवनत्वस्य ज्ञापिका वर्तते लक्षणं यदि बोद्धव्यमस्ति चेत् लृट् लकारस्य स्थाने नित्यमेव शत्रुशानचौ आदेशो भवतः इदानीं सर्वे यवनां सर्वे यवनाः एव यदा दूरदर्शनं प्रचलति तस्मिन् समये यथा किं वर्तते क्रीडा प्रचलति प्रतियोगिता मैच इत्यादिकं वा अन्यथापि किमपि भवति तदा तत्र तत् किं वर्तते उपधानम् इत्यादिकं गृहीत्वा तकिया इत्यादिकं गृहीत्वा तत्र एव खादन्ति मध्ये स्थापित्वा किमपि लेटनं कृत्वा कृत्वा खादन्ति तेन यवनत्वं सूचितं भवति यवनता वर्तते एषा नास्ति अस्माकं संस्कारः पुनः उत्थाय खादनम् एकस्मिन् स्थले अहं दृष्टवान् मोदीवर्यः कस्मिंश्चित् विवाहे गतवान् मोदीवर्यः तत्र सर्वे उत्थाय खादन्तः आसन् तदा मोदीवर्यः तत्र स्थाल्यां गृहीत्वा एकस्मिन् स्थले उपविश्य भोजनं कृतवान् उक्तवान् च एतत् नास्ति अस्माकं संस्कृतिः एतादृशं भोजनं न कर्तव्यम् अस्माभिः जनाः तेषां स्वीकुर्वन्ति वयं किमपि वदामः ततोपि न शृण्वन्ति तत्र पादयोः पादत्राणम् इत्यादिकं धारयित्वा पुनः उत्थाय एव खादनं पाशवीपद्धतिः वर्तते एषा गोमाता यथा खादति तथैव खादनेन अस्माकं शरीरे अपि विकृतिर्भवति तथा च संस्काराः अपि अस्माकं विकृताः भवन्ति शैष्यमाणाः भोक्ष्यन्ते यवनाः खादन्न गच्छामि तत्र उत्थाय खादति सः किं वर्तते गच्छनपि खादति सः मूर्खत्वं प्रदर्शयति
तद् न कर्तव्यम्। अन्यः कोऽपि तादृशप्रसङ्गः वर्तते तर्हि भिन्नः, किन्तु प्रतिदिनं तथैव समीचीनं न भवति। शैष्यमानः भोक्ष्यन्ते यवनाः। अभवत्। शतृशाण च प्रत्ययानां विचारः समाप्तः। अग्रे भिन्नानां प्रत्ययानां विचारः वर्तते, अत्रैव वयं तिष्ठामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शांति शांति शांति।